शोभित कौस्तुभः पद्मनाभो देवगर्भश्चन्द्र सूर्य विलोकनः जगन्नाथो लोकनाथो नीलाद्रीशः परो हरिः दीनबन्धुर्दया सिन्धुः कृपालुः जनरक्षकः तार्क्ष्योऽध्यायः कल्पतरुः विमला प्रीतिवर्धनः बलभद्रो वासुदेवो माधवो मधुसूदनः दैत्यरिः पुण्डरीकाक्षो वनमाली बलप्रियः ब्रह्मा विष्णु वृष्णिवंशो मुरारिः कृष्णकेशवः जीवपालश्च शूरः संसारपालकः एकोनेको मम प्रियो ब्रह्मवादी महेश्वरः द्विभुजश्च चतुर्बाहुः शतबाहुः सहस्रकाः पद्मपत्र विशालाक्षः पद्मगर्भ परो हरिः सर्वदेवा प्रियंकरः विश्वव्यापी दारुरूपश्चन्द्र सूर्य विलोचनः गुप्तगन्धोपलब्धिश्च तुलसी प्रीतिवर्धनः जगदीशः श्रीनिवासः श्रीपतिः श्रीगदाग्रजः पद्मपाणि रमूर्तिर्जगदाश्रयः पद्मनाभो निराकारः निर्लिप्तः पुरुषोत्तमः कृपाकारः जगद्व्यापी श्रीकारः शङ्खशोभितः समुद्रकोटिगम्भीरो देवता प्रीतिदः सदा सूरपातिर्भू
वसिष्ठो ब्रह्मपालकः जगत्पतिः सुराचार्यो जगद्व्यापी जितेन्द्रियः शत्रुनाशी कृपा सिन्धुर्कृपालुः परमेश्वरः देवत्राता देवमाता भ्राता बन्धुः पिता सखा बाणवृद्धस्तनूरूपो विश्वकर्मा बड़ो बड़ा परमः परपालकः अकारादिमकारान्तो मध्योकारः स्वरूपधृक् स्तुतिस्थायी स्वमपाश्च स्वाहाकारः स्वधाकारः सदा बृहत्पीता महापीता ब्राह्मणो ब्राह्मणप्रियः कल्पराजः खगपतिर्देवेशो देववल्लभः परमात्मा बलो राज्ञं माङ्गल्यं सर्वमङ्गलम्
चराश्रयः श्रीधरो हरि महाज्योतिर्महावीर्यो बलवांशा बलोद्भवा भूतकृद्भवनो देवो ब्रह्मचारी सुराधिपः सरस्वती सुराचार्यः सुरदेवः सुरेश्वराः मंत्रदो ज्ञानदाता च सर्वदाता परो हरिः परर्धिः परधर्मा च सर्वधर्मा नमस्कृताः क्षमादश्च दयादश्च सत्यदः सत्यपालकाः कंसरिः केशिनाशी च नाशनो दुष्टनाशनाः सर्वशास्त्र परिग्रहः धर्मकृतिर्महाधर्म धर्मात्मा धर्मबान्धवः मनः कर्ता महाबुद्धिर्महामहिमदायकः भूर्भुवस्व महामूर्तिः भीमो भीमा पराक्रमः चतुर्वेदः शुभङ्गो लोकदर्शनः श्यामळः शान्तमूर्तिश्च सुशान्तश्च तुरोत्तमः सामप्रीतिश्च रुक्प्रीतिर्जजुषोऽर्थर्वणप्रियः श्यामचन्द्रश्च चतुर्मूर्तिश्च
धनुर्बाहुश्चतुर्गतिः परं ब्रह्म ॐ निरालम्बनुरहिः सद्गतिः परमोहंसो जीवात्मा जननायकः मनश्चिन्त्यश्चित्तहारी मनोज्ञश्चापराधिकः ब्राह्मणो ब्रह्मजातीनामिन्द्रियाणां गतिः प्रभुः संभूत विप्रस्तु बाहुसंभूत राजकः भरवैश्यः पदो भूतः शूद्रो नित्योपनित्यकाः ज्ञानीमानी वर्णदश्च सर्वदः सर्वभूषिताः अनादिवर्णसन्देहो नानाकर्मोपरिस्थिताः सर्वदा देहधारी च बटको बटुगः सदा सर्वकर्म विधाता च ज्ञानदः करुणात्मकः पुण्यसम्पत्तिदाता च कर्ता हर्ता तथैव च सदा नीलाद्रिवासी च न दास्यश्च पुरन्दरः संभवः समुद्र पर्वतानां च गन्धर्वाणां तथाश्रयः श्रीकृष्णो देवकी पुत्रो मुरारिर्वेणुहस्तकः जगत्स्थायी जगद्व्यापी
सर्वसंसारभूतिदाः मथुरापुरवासी च द्वारिको द्वारिकापतिः वसन्तऋतुनाथश्च माधवः प्रीतिदः सदा श्यामबन्धुर्घनश्यामो घनाघनसमद्युतिः अनन्तकल्पवासी च कल्पसाक्षी च कल्पकृत् समानश्चोदानव्यानौ तथैव च पञ्चात्मा पञ्चतत्त्वं च शरणागतपालकः यत्किञ्चित् दृश्यते लोके तत्सर्वं जगदीश्वरः जगदीशो महद्ब्रह्म जगन्नाथ